क्षेत्रपालाय नमः। ओम पादनेभ्यो नमः। ओम मंडलेभ्यो नमः। ओम जयादी नमः। ओम जयादी नमः। ओम जयंती नमः। ओम अपराजिताय नमः। ओम अग्निमुखवेतालाय नमः। ओम प्रेतवाहनवेतालाय नमः। ओम कालान्तवेतालाय नमः। ओम धूम्राक्षवेतालाय नमः। ओम कंदाय नमः। ओम बीजाय नमः। ओम अंकुराय नमः। ओम नालाय नमः। ओम गंडकेभ्यो नमः। ओम गणेभ्यो नमः। ओम केसरेभ्यो नमः। ओम कन्निकादि नमः। ओम सूर्यमण्डलाय नमः। ओम सोममण्डलाय नमः। ओम मणिमण्डलाय नमः। ओम आत्मने नमः। ओम अंतरात्मने नमः। ओम परमात्मने नमः। ओम ज्ञानात्मने नमः। ओम पीठमण्डलाय नमः। ओम विष्णुवादाय नमः। ओम चेतनादि नमः। ओम नमः। ओम शांति नमः। ओम कांति नमः। ओम धृति नमः। ओम स्मृति नमः। ओम नित्य कमलासनाय नमः। ओम महालक्ष्मी चंडिकासनाय नमः। महालक्ष्मी चंडिकामूर्तये नमः। महाकाली चंडिकासनाय नमः। महाकाली चंडिकामूर्तये नमः। ओम महासरस्वती चंडिकासनाय नमः। महासरस्वती चक्रं त्रिशूलं पात्रं कमण्डलुः अलङ्करमुदामेभिराजकमलासनं सर्वदेवमयीमीशां महालक्ष्मीमिमां भजे। रहस्योक्तचण्डिकां ध्यायेते विद्यादेवाय नमः। नेत्रेभ्यो नमः। मूलमन्त्रपूर्वकं सर्वमयीं भक्तानुग्रहकारिणीं ज्योतिर्मयीं सर्वमङ्गलात्मिकां सपरिवारां महालक्ष्मीं चण्डिकां ध्यायामि। आवाहयामि। आवाहनादि योनिमुद्रां प्रदर्श्य हृदयादि अङ्गमन्त्राणि न्यस्य मूलमन्त्रपूर्वकं पाद्य आचमनीय अर्घ्यां कृत्वा मूलमन्त्रपूर्वकं मधुवर्गस्नानं समर्प्य मूलमन्त्रपूर्वकम् आभरणं समर्प्य मूलमन्त्रपूर्वकं भगवतीम् अलङ्कृत्य मूलमन्त्रपूर्वकं मन्त्रान् निवेद्य आत्मतत्त्व विद्यातत्त्व शिवतत्त्वादिवादी ओं ह्रीं चण्डिका परमेश्वरी नमः। आभरणपूजार्थमुद्देश्य प्रार्थ्य देवी सर्वजगन्माते ईश्वरप्रियकारिणी।